सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। कस्मिंश्चित् वने महान् वटवृक्षः कश्चन आसीत्। तत्र किञ्चन काकनीडम् आसीत्। अण्डानि अपि तत्र आसन्। गच्छति काले अण्डैः शावकाः बहिः आगताः। क्रमेण ते अवर्धन्त अपि। काकमाता शावकेभ्यः आहारदानसमये एवं चिन्तयति स्म। हन्त अहो देवस्य पक्षपातः। सृष्टौ मानवस्य स्थितिः अपि एवमेव। केचन सुन्दराः, अन्ये केचन कृष्णवर्णीयाः। पक्षिषु अपि एवमेव। कोकिलस्य कण्ठः इव मम कण्ठः नास्ति। शुकस्य इव मम रूपैश्चर्यं नास्ति। यदि देवः कृपां कुर्यात् तर्हि मम शावकानां च स्वर्णवर्णं याचिष्यामि अहम्। तदा अहमपि इतरे पक्षिणः इव गर्वेण व्यवहर्तुं शक्नुयाम् इति। सर्वदा एतादृश्या हीनभावनया खिद्यते स्म काकमाता। अत कदाचित् तत्र पञ्चवर्णशुकः कश्चन उड्डीय आगत्य वृक्षशाखायाः उपरि उपविष्टवान्। तं सुन्दरं शुकं दृष्ट्वा काकमातुः असूया प्रवृद्धा। एतस्य शुकस्य यत् सौन्दर्यं तत् मयि नास्ति खलु? एतस्य गानम् उड्डयनं च कर्णयोः नेत्रयोः च तृप्तिं जनयति। अहो, एतस्य दर्शनात् कियान् आनन्दः भवति इति काकमाता चिन्तयति आसीत्। तावता कुतश्चित् आगतः कश्चन बाणः शुकस्य कण्ठे लग्नः। शुकः सहसा वृक्षात् अपतत्। एतद् दृष्ट्वा काकमाता अतितरां भीता। इदानीं काकमाता अचिन्तयत्, यदि ममापि शुकसदृशं सौन्दर्यम् अभविष्यत् तर्हि अहमपि तीक्ष्णेन शरेण आहता अभविष्यं निश्चयेन। मम शावकाः विनाहारम् अनाथाः सन्तः मृताः अभविष्यन्। अहं देवविषये अन्यथा अभावयम्। देवस्य सृष्टिः व्यवस्थिता वर्तते। अव्यवस्थितं तु अस्माकं मनः एव इति। एतेन सत्यज्ञानेन काकमाता हीनभावनां विमुच्य आनन्देन शावकैः सह अजीवत्।